शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। देवदेव जगन्नाथा पुण्यश्रवणकीर्तना सप्ताहश्रवणं देवा सफलं कुरु सर्वदा। मनोरथो मदीयोऽयं सफलः सर्वदा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथाप्रकाशेन मदज्ञानं विनाशय। भवे भवे यदा भक्तिः पादयो तव जायते तदा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभुः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। संसारसागरं मग्ने दीनं मां करुणानिधे कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षकृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। जन्माद्यस्य यतोऽन्वयादितरतश्च अर्थेषु अभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। कस्मै येन विभासितोऽयमतुलं ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा। योगीन्द्राय तदात्मनाथ भगवद्राताय कारुण्यतः तच्छुद्धं विमलं विशोकममृतं सत्यं परं धीमहि। धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। कृष्णाय वासुदेवाय
देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये। पीताम्बरं करविराजितशङ्खचक्र कौमोदकीं सरसिजं करुणासमुद्रं राधासहायम् अतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे त्रयोदशोऽध्यायः। श्रीशुक उवाच निशम्य वाचं वदतः मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यः वासुदेव कथा आदृतः। विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षेः आदिराजस्य सत्तमा ब्रूहि मे श्रद्दधानाय विश्वक्सेन आश्रयः हि असौ। श्रुतस्य पुंसां सुचिरश्रमस्य ननु अञ्जसा सूरिभिः ईडितः अर्थः। यत् तद् गुण अनुश्रवणं मुकुन्दपादारविन्दं हृदयेषु येषां। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्ष्णः चरण उपधानं। प्रहृष्टरोमा भगवत्कथायां प्रणीयमानः मुनिः अभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातः स्वायम्भुवः मनुः प्राञ्जलिः प्रणतः च इदं वेदगर्भम् अभाषत। त्वम् एकः सर्वभूतानां जन्मकृद् वृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्। तद्विधेहि नमस्तुभ्यं कर्मसु ईड्य आत्मशक्तिषु। यत्कृत्वा इह यशः विश्वक् अमुत्र च भवेद्गतिः। ब्रह्मोवाच प्रीतः तुभ्यमहं तात स्वस्ति स्ताद्वां क्षितीश्वर। यद् निर्व्यळीकेन हृदा शाधि मा इति आत्मना अर्पितम्। एतावती आत्मजैः वीर कार्या हि अपचितिः गुरौ। शक्त्या अप्रमत्तैः गृह्येत सादरं गतमत्सरैः। स त्वम् अस्याम् अपत्यानि सदृश्यानि आत्मनः गुणैः उत्पाद्य शासधर्मेण गां यज्ञैः पुरुषं यज।
परं शुश्रूषणं मह्यं स्यात् प्रजा रक्षया नृप। भगवान् ते प्रजाभर्तुः ऋषिकेशः अनुतुष्यति। येषां न तुष्टः भगवान् यज्ञलिङ्गः जनार्दनः तेषां श्रमः हि अपार्थाय यद् आत्मा न आदृतः स्वयं। मनुरुवाच आदेशे अहं भगवतो वर्तेय अमीवसूदन। स्थानं तु इह अनुजानीहि प्रजानां मम च प्रभो। यद् ओकः सर्वसत्त्वानां मही मग्ना महा अम्भसि। अस्या उद्धरणे यत्नः देव देव्या विधीयतां। मैत्रेय उवाच परमेष्ठी त्वपां मध्ये तथा सन्नाम् अवेक्ष्य गां कथम् एनां समुन्नेष्य इति दध्यौ धिया चिरं। सृजतः मे क्षितिः वार्भिः प्लाव्यमाना रसां गता। अथा अत्र किम् अनुष्ठेयम् अस्माभिः सर्गयोजितैः। यस्य अहं हृदयाद् आसं स ईशः विदधातु मे इति अभिध्यायतः नासाविवरात् सहसा अनघ। वराहतोकः निरगाद् अङ्गुष्ठ परिमाणकः तस्य अभिपश्यतः खस्थः क्षणेन किल भारत। गजमात्रः प्रववृधे तद् अद्भुतम् अभून्महत्। मरीचिप्रमुखैः विप्रैः कुमारैः मनुना सह दृष्ट्वा तत् सौकरं रूपं तर्कयामास चित्रधा। किम् एतत् सौकरव्याजं सत्वं दिव्यम् अवस्थितम्। अहो बत आश्चर्यम् इदं नासाया मे विनिसृतं। दृष्टः अङ्गुष्ठ शिरोमात्रः क्षणाद् गण्डशिलासमः। अपि स्विद् भगवान् एष यज्ञः मे खेदयन्मनः इति मीमांसकः तस्य ब्रह्मणः सह सूनुभिः। भगवान् यज्ञपुरुषः जगर्ज अग इन्द्र सन्निभः। ब्रह्माणं हर्षयामास हरिः तान् च द्विजोत्तमान्। स्वगर्जितेन ककुभः प्रतिस्वनयता विभुः। निशम्यते घर्घरितं स्वखेदक्षयिष्णु मायामय सूकरस्य। जनः तपः सत्यनिवासिनः ते त्रिभिः पवित्रैः मुनयः अगृह्णन् स्म। तेषां सतां वेदवितानमूर्तिः ब्रह्म अवधार्य आत्मगुण अनुवादं विनद्य भूयः विबुधा उदयाय गजेन्द्रलीलः जलम् आविवेश। उत्क्षिप्तवाळः खचरः कठोरः सटा विधुन्वन् खर रोमश त्वक्। खुराहताभ्रः सितदंष्ट्र ईक्षा ज्योतिः बभासे भगवान् महीध्रः। घ्राणेन पृथ्व्याः पदवीं विजिघ्रन् क्रोड अपदेशः स्वयम् अध्वर अङ्गः। करालदंष्ट्रः अपि अकराल दृग्भ्याम् उद्वीक्ष्य विप्रान् गृणतः अविशत्कम्। स वज्रकूटाङ्ग निपात वेगविशीर्ण कुक्षिः स्तनयन् उदन्वान्। उत्सृष्टः दीर्घः ऊर्मिभुजैः इव अर्थः चुक्रोश यज्ञेश्वर पाहि मेति। खुरैः
क्षुरप्रैः दरयन् तदा आप उत्पारपारं त्रिपरू रसायां ददर्शगां तत्र सुषुप्सुः अग्रे यां जीवधानीं स्वयम् अभ्यधत्त स्वद्रंष्ट्रय उद्धृत्य महीं निमग्नां स उत्थितः संरुरुचे रसायाः तत्र अपि दैत्यं गदया आपतन्तं सनाभ सन्दीपित तीव्रमन्युः जघान रुन्धानम् असह्य विक्रमं सलीलयेभं मृगराड् इव अम्भसि तद् रक्तपङ्क अंकित गण्डतुण्डः यथा गजेन्द्रः जगतीं विभिन्दन् तमालनीलं सितदन्तकोट्या क्ष्माम् उत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयः अनुवाकैः विरिञ्चि मुख्या उपतस्थुः ईशं ऋषय ऊचुः जितं जितं ते अजित यज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद् रोमगर्तेषु निलिल्युः अध्वराः तस्मै नमः कारणसूकराय ते रूपं तव एतन् ननु दुष्कृत आत्मनां दुर्दर्शनं देव यद् अध्वर आत्मकं छन्दांसि यस्य त्वचि बर्हि रोमस्वाज्यं दृशि तु अङ्घ्रिषु चातुर्होत्रं सृक्तुण्ड आसीत् स्रुव ईश नासयोः इडा उदरे चमसाः कर्णरन्ध्रे प्राशित्रम् आस्ये ग्रसने ग्रहास्तु ते यत् चर्वणं ते भगवन् अग्निहोत्रं दीक्षा अनुजन्म उपसदः शिरोधरं त्वं प्रायणीय उदयनीय द्रंष्ट्रः जिह्वा प्रवर्ग्यः तव शीर्षकं क्रतोः सभ्य अवसथ्यं चितयः असवः हिते सोमः तु रेतः सवनानि अवस्थितिः संस्था विभेदाः तव देव धातवः सत्राणि सर्वाणि शरीरसन्धिः त्वं सर्वयज्ञक्रतुः इष्टिबन्धनः नमो नमस्ते अखिल मन्त्रदेवताद्रव्याय सर्वक्रतवे क्रिया आत्मने वैराग्य भक्त्या आत्मजय अनुभावित ज्ञानाय विद्यागुरवे नमो नमः वैराग्य भक्त्या आत्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्रा अग्रकोट्या भगवन् त्वया धृता विराजते भूधर भूः स भूधरा यथा वनात् निस्सरतः दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेन अथ दता धृतेन ते चकास्ति शृङ्ग ऊढगणेन भूयसा कुलाचलेन्द्रस्य यथा एव विभ्रमः संस्थापय येनां जगतां सतस्थुषां लोकाय पत्नीम् असि मातरं पिता विधेम च अस्यै नमसा सह त्वया यस्यां स्वतेजः अग्निम् इव अरणौ अधाः कः श्रद्दधीतः अन्यतमः
तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयः असौ त्वयि विश्वविस्मये यो मायया इदं ससृजे अतिविस्मयं विधुन्वता वेदमयं निजं वपुः जनः तपः सत्यनिवासिनः वयं सटाशिखः उद्धूत शिव अम्बु बिन्दुभिः विमृज्यमाना भृशमीश पाविताः स वै बत भ्रष्टमतिः तव ईशते यः कर्मणां पारम् अपारकर्मणः यद् योगमायागुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि शम् मैत्रेय उवाच इति उपस्थीयमानः तैः मुनिभिः ब्रह्मवादिभिः सलिले स्वखुराक्रान्त उपाधत्त अविता अवनिं स इत्थं भगवान् उर्वीं विश्वक्सेनः प्रजापतिः रसाय लीलया उन्नीताम् अप्सु न्यस्य ययौ हरिः य एवम् एतां हरिमेधसः हरेः कथां सुभद्रां कथनीयमायिनः शृण्वीत भक्त्या श्रवयेत वोषतीं जनार्दनः अस्य आशु हृदि प्रसीदति तस्मिन् प्रसन्ने सकल आशिषां प्रभो किं दुर्लभं ताभिः अलं लव आत्मभिः अनन्यदृष्ट्या भजतां गुह आशयः स्वयं विधत्ते स्वगतिं परः परां को नाम लोके पुरुषार्थसारवित् पुराकथानां भगवत्कथासुधाम् आपीय कर्णाञ्जलिभिः भवापहाम् अहो विरज्येत विना नरेतरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावनानुवर्णने नाम त्रयोदशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। अथ श्रीमद्भागवते तृतीयस्कन्धे त्रयोदशोऽध्यायः। श्रीशुक उवाच निशम्य वाचं वदतो मुनेः पुण्यतमां नृप भूयः पप्रच्छ कौरव्यो वासुदेवकथादृतः। विदुर उवाच स वै स्वायम्भुवः सम्राट् प्रियः पुत्रः स्वयम्भुवः प्रतिलभ्य प्रियां पत्नीं किं चकार ततो मुने। चरितं तस्य राजर्षेरादिराजस्य सत्तमा ब्रूहि मे श्रद्दधानाय विश्वक्सेनाश्रयो ह्यसौ। श्रुतस्य पुंसां सुचिरश्रमस्य नन्वञ्जसा सूरिभिरीडितोऽर्थः यत्तद्गुणानुश्रवणं मुकुन्दपादारविन्दं हृदयेषु येषाम्। श्रीशुक उवाच इति ब्रुवाणं विदुरं विनीतं सहस्रशीर्ष्णश्चरणोपधानं प्रहृष्टरोमा भगवत्कथायां प्रणीयमानो मुनिरभ्यचष्ट। मैत्रेय उवाच यदा स्वभार्यया साकं जातस्वायम्भुवो मनुः प्राञ्जलिः प्रणतश्चेदं वेदगर्भमभाषत। त्वमेकः सर्वभूतानां जन्मकृद्वृत्तिदः पिता अथापि नः प्रजानां ते शुश्रूषा केन वा भवेत्।
तद्विधेहि नमस्तुभ्यं कर्मस्वीड्यात्मशक्तिषु यत्कृत्वेह यशो विश्वगमुत्र च भवेद्गतिः। ब्रह्मोवाच प्रीतस्तुभ्यमहं तात स्वस्तिस्ताद्वां क्षितीश्वर यन्निर्व्यलीकेन हृदा शाधिमेत्यात्मनार्पितम् एतावत्यात्मजैर्वीर कार्याह्यपचितिर्गुरौ शक्त्या प्रमत्तैर्गृह्येत सादरं गतमत्सरैः स त्वमस्यामपत्यानि सदृशान्यात्मनो गुणैः उत्पाद्य शासधर्मेण गां यज्ञैः पुरुषं यज परं शुश्रूषणं मह्यं स्यात् प्रजारक्षया नृप भगवांस्ते प्रजाभर्तुर्हृषीकेशोऽनुतुष्यति येषां न तुष्टो भगवान् यज्ञलिङ्गो जनार्दनः तेषां श्रमो ह्यपार्थाय यदात्मा नादृतस्वयं मनुरुवाच आदेशेऽहं भगवतो वर्तेयामि वसूदन स्थानं त्विहानुजानीहि प्रजानां मम च प्रभो यदोकः सर्वसत्त्वानां महीमग्नामहाम्भसि अस्या उद्धरणे यत्नो देवदेव्या विधीयताम् मैत्रेय उवाच परमेष्ठी त्वपां मध्ये तथा सन्नामवेक्ष्य गां कथमेनां समुन्नेष्य इति दध्यौ धिया चिरं सृजतो मे क्षितिर्वार्भिः प्लाव्यमाना रसां गता अथात्र किमनुष्ठेयमस्माभिः सर्गयोजितैः यस्याहं हृदयादासं स ईशो विदधातु मे इत्यभिध्यायतो नासा विवरात् सहसा नघ वराहतोको निरगादङ्गुष्ठपरिमाणकः तस्याभिः पश्यतः खस्तः क्षणेन किल भारत गजमात्रः प्रववृधे तदद्भुतमभून्महत् मरीचिप्रमुखैर्विप्रैः कुमारैर्मनुना सह दृष्ट्वा तत्सौकरं रूपं तर्कयामास चित्रधा किमेतत्सौकरव्याजं सत्वं दिव्यमवस्थितम् अहो बताश्चर्यमिदं नासायामे विनिसृतं दृष्टोऽङ्गुष्ठः शिरोमात्रः क्षणाद् गण्डशिलासमः अपि स्विद्भगवानेष यज्ञो मे खेदयन्मनः इति मीमांसतस्तस्य ब्रह्मणः सह सूनुभिः भगवान् यज्ञपुरुषो जगर्जागेन्द्रसन्निभः ब्रह्माणं हर्षयामास हरिस्तांश्च द्विजोत्तमान् स्वगर्जितेन ककुभः प्रतिस्वनयता विभुः निशम्यते घर्गरितं स्वखेदक्षयिष्णु मायामयसूकरस्य जनस्तपः सत्यनिवासिनस्ते त्रिभिः पवित्रैर्मुनयो गृणन् स्म तेषां सतां वेदवितानमूर्तिर्ब्रह्मावधार्यात्मगुणानुवादं विनद्य भूयो विबुधोदयाय गजेन्द्रलीलो जलमाविवेश उत्क्षिप्तवालखचरकठोरः सटाविधुन्वन् खररोमशत्वक् खुराहताभ्रः सितधंष्ट्रयीक्षा ज्योतिर्बभासे भगवान् महीध्रः घ्राणेन पृथ्व्याः पदवीं विजिघ्रन् क्रोडापदेशस्वयमध्वराङ्गः करालदंष्ट्रोऽप्यकरालदृग्भ्याम् उद्वीक्ष्य विप्रान् गृणतो विशत्कम् स वज्रकूटाङ्गनिपातवेगविशीर्णकुक्षिः स्तनयन्नुदन्वान्
उत्सृष्टो दीर्घोर्मिभुजैरिवार्तश्चुक्रोशयज्ञेश्वर पाहि मेति खुरैः क्षुरप्रैर्दरयंस्तदाप उत्पारपारं त्रिपरूरसायां ददर्शगां तत्र सुषुप्सुरग्रे यां जीवधानीं स्वयमभ्यधत्त स्वद्रंष्ट्रयोद्धृत्य महीं निमग्नां स उत्थितः संरुरुचेरसायाः तत्रापि दैत्यं गदया पतन्तं सुनाभसन्दीपिततीव्रमन्युः जघानरुन्धानमसह्यविक्रमं सलीलयेभं मृगराडिवाम्भसि तद्रक्तपङ्काङ्कितगण्डतुण्डो यथा गजेन्द्रो जगतीं विबिन्दन् तमालनीलं सितदन्तकोट्या क्ष्मामुत्क्षिपन्तं गजलीलयाङ्ग प्रज्ञाय बद्धाञ्जलयोनुवाकैः विरिञ्चि मुख्या उपतस्थुरीशं ऋषय ऊचुः जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्तेषु निलिल्युरध्वरास्तस्मै नमः कारणसूकरायते रूपं तवैतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचिबर्हिरोमस्वाज्यं दृशि त्वङ्घ्रिषु चातुर्होत्रं सृक्तुण्ड आसीत् स्रुवयीशनासयोरिडोदरे चमसा कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षाणुजन्मोपसदशिरोधरं त्वं प्रायणीयोदयनीयद्रंष्ट्रः जिह्वाप्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवोहिते सोमस्तुरेतः सवनान्यवस्थितिः संस्थाविभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलमन्त्रदेवताद्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावितज्ञानाय विद्यागुरवे नमो नमः वैराग्यभक्त्यात्मजयानुभावितज्ञानाय विद्यागुरवे नमो नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीवराहमूर्ति की जय द्रंष्ट्राग्रकोट्या भगवंस्त्वया धृता विराजते भूधरभूस्सभूधरा यथा विनान्निस्सरतो दता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दता धृतेन ते चकास्ति शृङ्गोढगणेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवार्णावधाः कश्रद्दधीतान्यतमस्तव प्रभो रसां गता या भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माययेदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुः जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिः विमृज्यमाना भृशमीशपाविताः स वै बत भ्रष्टमतिस्तवैषते यः कर्मणां पारमपारकर्मणः
यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहिशम् मैत्रेय उवाच इत्युपस्थीयमानस्तैर्मुनिभिर्ब्रह्मवादिभिः सलिले स्वखुराक्रान्त उपाधत्तावितावनिं स इत्थं भगवानुर्वीं विश्वक्सेनः प्रजापतिः रसाया लीलयोन्नीतामप्सुन्यस्य ययौ हरिः य एवमेतां हरिमेधसो हरेः कथां सुभद्रां कथनीयमायिनः शृण्वीत भक्त्या श्रवयेत वोषतीं जनार्दनोऽस्याशु हृदि प्रसीदति तस्मिन् प्रसन्ने सकलाशिषां प्रभौ किं दुर्लभं ताभिरलं लवात्मभिः अनन्यदृष्ट्या भजतां गुहाशयः स्वयं विधत्ते स्वगतिं परः परां को नाम लोके पुरुषार्थसारवित् पुराकथानां भगवत्कथासुधाम् आपीय कर्णाञ्जलिभिर्भवापहाम् अहो विरज्येत विना नरेतरम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे वराहप्रादुर्भावानुवर्णने नाम त्रयोदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।